ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यग्नो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते णिच् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षोडशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ तावत् तत्र चापयति चाययति नाम स्वादिगणे चीयधातुः यः तस्य एतद्रूपद्वयं पठितम्। आत्वपक्षे चापयति तदभावपक्षे चाययति इति। पुनश्च स्फुरोरणौ इत्यत्र धातुसम्बद्धमपि रूपद्वयम्। आत्वपक्षे स्फारयति तदभावे स्फोरयति इति पठितम्। अन्यानि अपि अन्येषु लकारेषु अपि सर्वाणि रूपाणि अत्र दृष्टानि। ततः उभौ साभ्यासस्य इति णत्वे विशेषः दृष्टः। साभ्यासस्य अनितेः उभौ नकारौ णत्वं प्राप्नुतः निमित्ते सति प्राणिणत् इति उदाहरणं तत्र दृष्टम्। अन्धातोः णिन्तानि रूपाणि प्र उपसर्गपूर्वकतया सर्वेषु च लकारेषु अस्माभिः दृष्टानि। ततः तत्र इणधातोः स्थाने गमि इति आदेशविधायकं सूत्रम् अस्माभिः पठितम्। णौ गमिरबोधने इति। तत्र इणो गमिः स्यात्। णौ तत्र इकारः उच्चारणार्थकः इत्युक्तम्। अतः गमयति इति रूपं तत्र साधितम्। बोधनार्थे तु तत्र अयं गमिः इति आदेशः न भवति। अतः प्रत्याययति इत्येव तत्र रूपं भवति इत्युक्तम्। इण्वदिकः इति पूर्वं पठिता व्यवस्था इणधातोः इकधातोः विषये या पठिता सा स्मारिता। इकः इणोद्भावो भवति इति। अधिगमयति इति तत्र रूपम् अस्माभिः दृष्टम्। अधि उपसर्गपूर्वकतया अधिः इत्यस्य इक इत्यस्य धातोः इकस्मरणे इति धातोः प्रयोगः भवति इति च पूर्वमस्माभिः पठितमासीत्। ततः हनस्तो चिण्णलोः इति पूर्वं तत्र तत्त्वं नाम तकारान्तादेशः यः हन्धातोः पठितः सः स्मारितः। होहन्तिरण्येषु इति कुत्वे च सति घातयति इति रूपं भवति इति अस्माभिः तत्र पठितं। किञ्च ईर्ष्यधातुः यः ईर्ष्यार्थः पूर्वं भ्वादिगणे पठितः तस्य चर्चा इदानीम् आरब्धा वर्तते। नाम गतपाठे एव आरम्भः कृतः आसीत् तत्सम्बद्धस्य सूत्रस्य चर्चायाः। नैव एतत् सम्बद्धस्य धातोः चर्चायाः आरम्भः कृतः आसीत्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। इण्वदिक इति अधिगमयति इति स्मारयति इत्यर्थः। हन्ते ङिति ङिति च तकारादेशम् उक्तं णौ स्मारयति हनस्तो चिण्णलोः इति कुत्वमिति हस्येति शेषः उपधावृद्धिं मत्वा आह घातयति इति लुङि अजीघतत् ईर्ष्यति इति ईर्ष्यते रणौ रूपम् इति एतावत् पर्यन्तम् अस्माभिः पठितम्। इदानीम् अग्रे एतावान् विशेषः अस्माकं गते षोडशे पाठे प्रवृत्तः। अधुना तावत् णिच् प्रकरणस्यास्य तत्र सप्तदशः पाठः अस्माकं क्रमे आरब्धो भवति।
इदानीम् अग्रे किमुच्यमानम् अस्ति नाम तदेव ईर्ष्यधातोः विषये। तत्र ईर्ष्य एतस्मात् णिचि ईर्षी इति धातुः अस्माभिः साधितः आसीत्। लुङि तु अत्र विशेषः वक्ष्यते। लुङः पूर्वमादौ अत्र वयं रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे ईर्ष्यति नैव ईर्ष्ययति, ईर्ष्ययतः, ईर्ष्ययन्ति एवं खलु। नाम ईर्षां कारयति इति भावः। मध्यमपुरुषे ईर्ष्ययसि, ईर्ष्ययथः, ईर्ष्ययथ, ईर्ष्ययामि, ईर्ष्ययावः, ईर्ष्ययामः। आत्मनेपदपक्षे ईर्ष्ययते, ईर्ष्ययेते, ईर्ष्ययन्ते, ईर्ष्ययसे, ईर्ष्येथे, ईर्ष्ययध्वे, ईर्ष्यये, ईर्ष्ययावहे, ईर्ष्ययामहे। लिटि परस्मैपदपक्षे ईर्ष्ययाञ्चकार, ईर्ष्ययाञ्चक्रतुः, ईर्ष्ययाञ्चक्रुः, ईर्ष्ययाञ्चकर्थ, ईर्ष्ययाञ्चक्रतुः, ईर्ष्ययाञ्चक्र, ईर्ष्ययाञ्चकार, ईर्ष्ययाञ्चकर, ईर्ष्ययाञ्चकृव, ईर्ष्ययाञ्चकृम। भूरिटि ईर्ष्ययां बभूव, ईर्ष्ययां बभूवतुः, ईर्ष्ययां बभूवुः, ईर्ष्ययां बभूविध, ईर्ष्ययां बभूवथुः, ईर्ष्ययां बभूव, ईर्ष्ययां बभूव, ईर्ष्ययां बभूविव, ईर्ष्ययां बभूविम। असिलिटि ईर्ष्ययामास, ईर्ष्ययामासतुः, ईर्ष्ययामासुः, ईर्ष्ययामासिथ, ईर्ष्ययामासथुः, ईर्ष्ययामास, ईर्ष्ययामास, ईर्ष्ययामासिव, ईर्ष्ययामासिम। ततः आत्मनेपदपक्षे ईर्ष्ययाञ्चक्रे, ईर्ष्ययाञ्चक्राते, ईर्ष्ययाञ्चक्रिरे, ईर्ष्ययाञ्चकृषे, ईर्ष्ययाञ्चक्राथे, ईर्ष्ययाञ्चकृध्वे, ईर्ष्ययाञ्चक्रे, ईर्ष्ययाञ्चकृवहे, ईर्ष्ययाञ्चकृमहे। ततः इति आत्मनेपदपक्षे रूपाणि उक्तानि। इदानीं लुटि परस्मैपदपक्षे ईर्ष्ययिता, ईर्ष्ययितारौ, ईर्ष्ययितारः, ईर्ष्ययितासि, ईर्ष्ययितास्थः, ईर्ष्ययितास्था, ईर्ष्ययितास्मि, ईर्ष्ययितास्वः, ईर्ष्ययितास्मः। आत्मनेपदपक्षे ईर्ष्ययिता, ईर्ष्ययितारौ, ईर्ष्ययितारः, ईर्ष्ययितासि, ईर्ष्ययितास्थः, ईर्ष्ययितास्था, ईर्ष्ययितास्मि, ईर्ष्ययितास्वः, ईर्ष्ययितास्मः। ततः लृटि परस्मैपदपक्षे ईर्ष्ययिष्यति, ईर्ष्ययिष्यतः, ईर्ष्ययिष्यन्ति, ईर्ष्ययिष्यसि, ईर्ष्ययिष्यथः, ईर्ष्ययिष्यथ, ईर्ष्ययिष्यामि, ईर्ष्ययिष्यावः, ईर्ष्ययिष्यामः। आत्मनेपदपक्षे ईर्ष्ययिष्यते, ईर्ष्ययिष्येते, ईर्ष्ययिष्यन्ते, ईर्ष्ययिष्यसे, ईर्ष्ययिष्येथे, ईर्ष्ययिष्यध्वे, ईर्ष्ययिष्ये, ईर्ष्ययिष्यावहे, ईर्ष्ययिष्यामहे। ततः लोटि परस्मैपदपक्षे ईर्ष्ययतु, ईर्ष्ययतात्, ईर्ष्ययताम्, ईर्ष्ययन्तु, ईर्ष्ययथाः नैव ईर्ष्यय, ईर्ष्ययतात्, ईर्ष्ययताम्, ईर्ष्ययतम्, ईर्ष्ययत, ईर्ष्ययाणि णत्वं भविष्यति, ईर्ष्ययाव, ईर्ष्ययाम। आत्मनेपदपक्षे ईर्ष्ययताम्, ईर्ष्ययेताम्, ईर्ष्ययन्ताम्, ईर्ष्ययथाः, ईर्ष्ययेथाम्, ईर्ष्ययध्वम्, ईर्ष्यये, ईर्ष्ययावहे नैव ईर्ष्ययै, ईर्ष्ययावहै, ईर्ष्ययामहै। लङि तु आटश्च आडजादीनाम् आटश्च इति स्मर्तव्यम्। ऐर्ष्ययत्, ऐर्ष्ययताम्, ऐर्ष्ययन्, ऐर्ष्ययः, ऐर्ष्ययतम्, ऐर्ष्ययत, ऐर्ष्ययम्, ऐर्ष्ययाव, ऐर्ष्ययाम। आत्मनेपदपक्षे ऐर्ष्ययत, ऐर्ष्ययेताम्, ऐर्ष्ययन्त,
ऐर्ष्ययथाः ऐर्ष्ययेथाम् ऐर्ष्ययध्वम् ऐर्ष्यये ऐर्ष्ययावहि ऐर्ष्ययामहि विधिलिङ्गे परस्मैपदपक्षे ईर्ष्ययेत् ईर्ष्ययेताम् ईर्ष्ययेयुः ईर्ष्ययेः ईर्ष्ययेतम् ईर्ष्ययेत ईर्ष्ययेयम् ईर्ष्ययेव ईर्ष्ययेम् येयम् ईर्ष्ययेम आत्मनेपदपक्षे ईर्ष्ययेत ईर्ष्ययेयाताम् ईर्ष्ययेरन् ईर्ष्ययेथाः ईर्ष्ययेयाथाम् ईर्ष्ययेध्वम् ईर्ष्ययेय ईर्ष्ययेवहि ईर्ष्ययेमहि ततः आशीलिङ्गे परस्मैपदपक्षे ईर्ष्यात् ईर्ष्यास्ताम् ईर्ष्यासुः ईर्ष्याः ईर्ष्यास्तम् ईर्ष्यास्त ईर्ष्यासम् ईर्ष्यास्व ईर्ष्यास्म आत्मनेपदपक्षे ईर्ष्यैषीष्ट ईर्ष्यैषीयास्ताम् ईर्ष्यैषीरन् ईर्ष्यैषीष्ठाः ईर्ष्यैषीयास्थाम् ईर्ष्यैषीध्वम् ईर्ष्यैषीय ईर्ष्यैषीवहि ईर्ष्यैषीमहि समीचीनम् इदानीम् अग्रे वक्तव्यमिति व्याख्याता कथयति मूले पश्यामः वार्तिकम् अस्ति ईर्ष्यते तृतीयस्येति वक्तव्यम् कथयति द्वित्वमिति शेषः नाम द्वित्वविषये इदं वर्तते तत्र अजादेर्द्वितीयस्य इत्यत्र इदं पठ्यते कोऽर्थः नाम ईर्ष्यते तृतीयस्येति वक्तव्यं कथयति अग्रे इति वार्थ इति मूले पश्यामः तृतीयस्य व्यञ्जनस्य तृतीयैकाच इति वा अर्थः नाम द्विविधः अर्थः अत्र वर्तते एकः अर्थः तु तृतीयव्यञ्जनस्य ईर्षधातौ यत् तृतीयं व्यञ्जनं तस्य अपि च तृतीय एकाचः एवं खलु एकाच् समुदायः यः तस्य वा न वा ईर्षधातुः यः वर्तते तस्य तृतीयव्यञ्जनस्य अथवा तृतीय एकाचः समुदायस्य द्वित्वं भवति एवम् उच्यते भाष्ये एव इदं वार्तिकं पठ्यते तत्र कथयति नन्द्राः इति सूत्रभाष्ये स्पष्टमिदम् एवं खलु आद्ये इति मूले उक्तं खलु नाम तर्हि द्विविधः अर्थः अस्ति खलु द्वेधः अर्थः अस्ति खलु कथयति आद्ये षकारस्य द्वित्वं वारयितुमिदं नाम तृतीयस्य व्यञ्जनस्य इति पक्षे इत्यर्थः ईर्ष्य इति अस्ति खलु तर्हि षकारस्य द्वित्वं न भवतु इ पश्यन्तु ऋ ष य त्रीणि व्यञ्जनानि सन्ति खलु अत्र यकारस्य एव द्वित्वं भवतु इति कथयति द्वितीये अजादेर्द्वितीयस्य इत्यस्य अपवादतया सन्नन्ते प्रवर्तते कथयति षकारस्य अन्यथा मूले उक्तं खलु नैव आदौ प्रथमे एव विचारः क्रियमाणः अस्ति व्याख्यात्र आद्य षकारस्य द्वित्वं वारयितुमिदं कथयति अन्यथा ईर्ष्य इ अत इति स्थिते नन्द्राः संयोगादयः इति रेफं वर्जयित्वा षकारसहितस्य ऋषि अत्र एवम् किम् उक्तं रेफं वर्जयित्वा षकारसहितस्य षि एवमेवं षि इत्यस्य द्वित्वं स्यात् ततश्च उत्तरखण्डे णिलोपे ऐर्षिष्यत् एवं खलु ऐर्षिष्यत् इति स्यात् ऐर्षिष्यत् कथयति ऐर्ष्ययत् इति इष्टं न स्यात् इति भावः कथयति अतस्तृतीयव्यञ्जनस्य इत्युक्तम्
एवञ्च यकारमात्रस्य द्वित्वनिलोपे संयुक्तद्वियकारम् इष्टं सिद्ध्यति इत्यर्थः प्रथमव्याख्यानम् आदाय। द्वितीय इति अग्रे कथयति। मूले उक्तं खलु द्वितीये तु अजादेर्द्वितीयस्य इत्यस्य अपवादतया सन्नन्ते प्रवर्तते। कथयति तृतीयैकाच् इति व्याख्याने इत्यर्थः। एवं खलु कथयति सन्नन्ते प्रवर्तते उक्तवार्तिकमिति शेषः। नाम अस्य द्वितीयः अर्थः यः वार्तिकस्य अस्ति तस्य तु सन्नन्ते प्रयोजनमस्ति इति कथयति। कथयति सनि इति ईर्ष्य ईस इति स्थिते ईर्ष्य इति प्रथमैकाच् षिस् इति द्वितीयैकाच् स इति तृतीयैकाच् इति स्थितिः। किं कथयति इति स्थिते ईर्ष्य इति प्रथमैकाच् ष्यस् इति द्वितीयैकाच् स इति तृतीयैकाच् इति स्थितिः। नाम एवं रीत्या तत्र एकाचवयवाः ये भवन्ति ते सर्वेपि परिगणिताः। कथयति तत्र तृतीयैकाचः सम्भवात् तस्य द्वित्वविधिः। नाम सन्नन्तः यत्र भवति धातु तत्र तृतीयैकाच् अपि लभ्यते। अन्यथा अजादेर्द्वितीयस्य इति स्यादिति भावः इति तस्य प्रयोजनं सन्नन्ते अग्रे अस्माभिः स्फुटीकरिष्यते। एवं खलु मूले कथयति ऐर्ष्ययत् यकारस्य द्वित्वपक्षे इदं रूपं। तद् व्याख्याता कथयति ऐर्ष्ययत् यकारमात्रस्य द्वित्वनिलोपे संयुक्तद्वियकारं रूपम् इदं भवति। अग्रे कथयति अथ द्वितीयव्याख्यायां रूपमाह ऐर्षिष्यत् कथयति तदुपपादयति द्वितीयव्याख्यायामपि द्वितीयव्याख्यायामिति कथयति द्वितीयव्याख्यायां णिजन्ताच्चङि षकारः एव अभ्यासे श्रूयते। कथयति ण्यन्ताच्चङि ईर्ष्य इ अत इति स्थिते नन्द्रासंयोगादयति निषेधात् रेफं वर्जयित्वा अजादेर्द्वितीयस्य इति षि इत्यस्य द्वित्वं न तु यकारमात्रस्य प्रथमव्याख्याने एव तृतीयव्यञ्जनस्य इत्युक्तेः। तत्र षि इत्यस्य द्वित्वे कृते अभ्यासे षकारः एव हल् इकारशिरस्कः श्रूयते न तु यकारोऽपि इत्यर्थः। कुत इत्यतः हलादिशेषादिति हलादिशेषात् इत्युक्तम्। अग्रे कथयति ननु तृतीयस्य एकाचः इति द्वितीयव्याख्यायाम् इह द्वितीयस्य एकाचः कथं द्वित्वम् इत्यत आह द्वित्वं तु द्वितीयस्यैव। एषापि समस्या अस्ति खलु यतोहि तृतीयः एकाच् अत्र न भवति तत्तु सन्नन्ते भवति इति पूर्वमुक्तं खलु। इत्यत आह द्वित्वं तु द्वितीयस्यैव। कथयति एकाचः इति शेषः कुत इत्यत आह तृतीयाभावेन इति। कथयति तृतीयाभावेन प्रकृतवार्तिका प्रवृत्तेः। कथयति तद् अग्रे प्रतिपादयति अपि ईर्ष्य इ अत इत्यत्र ईर्ष्य इति ईर्ष्य इति प्रथमैकाच् ऋषि इति द्वितीयैकाच् न तु चङि परे तृतीयैकाच् अस्ति। तृतीयैकाच् अत्र नास्ति एव। अतः अत्र तृतीयैकाचः इति वार्तिकं न प्रवर्तते। तस्मात् द्वितीयस्यैव एकाचः द्वित्वम् इत्यर्थः। अजादेर्द्वितीयस्य इति भावः। एवञ्च तृतीयस्यैकाचः इति वार्तिकं सन्नन्ते एव प्रवर्तते। ईर्ष्यतेः आमः सत्त्वेन ततः परस्य लिटो भावादिति बोध्यम्। एषा पङ्क्तिः मध्ये कुतः उच्यते ईर्ष्यतेः आमः सत्त्वेन ईर्ष्यतेः आम् इति भवति ततः परस्य लिटः अभावात् इति बोध्यम्। अस्याः पङ्क्तेः सन्दर्भः अत्र अस्ति वा अस्ति प्रायः एकक्षणं किमुक्तम् एवञ्च तृतीयस्यैकाचः इति वार्तिकं सन्नन्ते एव प्रवर्तते। नाम सन्नन्ते एव प्रवर्तते। अत्र तु तृतीयैकाच् न लभ्यते इति कृत्वा द्वितीयैकाचः एव द्वित्वं भवति इति खलु। अग्रे कथयति ईर्ष्यतेः आमः सत्त्वेन नाम आम् इति भवति एव केन कास्यने काजां वक्तव्यः लिटि ततः परस्य
लिटः अभावात् नाम आमन्तात् परतः लिट् न खलु भवति वा न वा तस्मात् परतः तु धातोः अनुप्रयोगः क्रियते लिटि परतः च तत्र द्वित्वं न भवति ईर्ष्याम् इति भवति खलु ईर्ष्याञ्चकार कथं रूपाणि साधितानि अस्माभिः आम् ईर्ष्ययाञ्चकार एवम् ईर्ष्ययां तर्हि ईर्ष्ययां तत्र कदाचित् तृतीयः एकाच् लभ्येतापि यतोहि तत्र द्वित्वप्रसङ्गः भवति खलु लीडादिषु किं लिटितः तुरनभ्यासस्य परन्तु तदपि अत्र न प्रवर्तते कुतः यतः परतः लिट् खलु अपेक्षितः लिट् तु तत्र न लभ्यते तत्र तु किम् इत्युच्यते लिट् पराः कृभ्वस्तयः प्रयुज्यन्ते वा न वा एतदर्थम् एषा पङ्क्तिः अत्र उक्ता वर्तते इति ईर्ष्यधातोः सन्दर्भे कश्चन विशेषः अत्र उक्तः इदानीं प्रकृते अग्रे नाम लृङ्लकारः अपि भवति खलु अतः तत्र लृङ्लकारस्यापि रूपाणि वदामः आडदादिनमित्यनेन आडागमः वृद्धिश्च आटश्चेत्यनेन भविष्यति अतः ऐर्ष्ययिष्यत् ऐर्ष्ययिष्यताम् ऐर्ष्ययिष्यन् ऐर्ष्ययिष्यः ऐर्ष्ययिष्यतम् ऐर्ष्ययिष्यत नैव अस्माभिः लुङः सर्वाणि रूपाणि तु नोक्तानि खलु लुङि अपि रूपाणि भविष्यन्ति खलु आम् तर्हि मूले दत्तं खलु एकं रूपम् ऐर्ष्ययत् आदौ एवं रीत्या नाम वार्तिकस्य प्रथमवाक्यप्रवृत्तिः नाम यकारस्य एव द्वित्वे सति एवं रूपाणि भवन्ति इति एतद् अस्य रूपाणि कथयामः ऐर्ष्ययत् ऐर्ष्यताम् ऐर्ष्यन् ऐर्ष्ययत् ऐर्ष्ययः ऐर्ष्ययतम् ऐर्ष्ययत ऐर्ष्ययम् ऐर्ष्ययाव ऐर्ष्ययाम आत्मनेपदपक्षे ऐर्ष्ययत ऐर्ष्येताम् ऐर्ष्यन्त ऐर्ष्यथः ऐर्ष्येथाम् ऐर्ष्यध्वम् ऐर्ष्ये ऐर्ष्यावहि ऐर्ष्यामहि इदानीं द्वितीयैकाचः द्वित्वपक्षे मानव ऐर्शिष्यत् ऐर्शिष्यताम् ऐर्शिष्यन् ऐर्शिष्यः ऐर्शिष्यतम् ऐर्शिष्यत ऐर्शिष्यम् ऐर्शिष्याव ऐर्शिष्याम आत्मनेपदपक्षे ऐर्शिष्यत ऐर्शिष्येताम् ऐर्शिष्यन्त ऐर्शिष्यथाः ऐर्शिष्येथाम् ऐर्शिष्यध्वम् ऐर्शिष्ये ऐर्शिष्यावहि ऐर्शिष्यामहि इति अत्र रूपाणि भवन्ति इदानीं लृङ्लकारे रूपाणि कथयामः आम् तत्र ऐर्ष्ययिष्यत् ऐर्ष्ययिष्यताम् ऐर्ष्ययिष्यताम् ऐर्ष्ययिष्यन् ऐर्ष्ययिष्यः ऐर्ष्ययिष्यतम् ऐर्ष्ययिष्यत ऐर्ष्ययिष्यम् ऐर्ष्ययिष्याव ऐर्ष्ययिष्याम आत्मनेपदपक्षे ऐर्ष्ययिष्यत ऐर्ष्ययिष्येताम् ऐर्ष्ययिष्यन्त ऐर्ष्ययिष्यथाः ऐर्ष्ययिष्येथाम् ऐर्ष्ययिष्यध्वम् ऐर्ष्ययिष्ये ऐर्ष्ययिष्यावहि ऐर्ष्ययिष्यामहि इति च लृङ्लकारे रूपाणि भवन्ति इदानीं कश्चन विशेषः अग्रे उच्यमानः वर्तते नाम काव्ये कश्चन प्रयोगः वर्तते तस्य प्रयोगस्य साधुत्वासाधुत्वविचारः क्रियमाणः वर्तते कः सः प्रयोगः व्याख्याता आरभते किं कथयति ननु प्रार्थयन्ति शयनोत्थितं प्रियाः इति माघकाव्ये प्रार्थयन्ति इति न चौरादिकस्वार्थिकनिजन्तम् एवं खलु अस्माभिः तत्र
यद्यपि अयं धातुः पठितः वर्तते, कः अर्थ उपयाज्ञाय भवन्तः स्मरेयुः। तत्र चुरादिगणे अयं धातुः पठ्यते। अपि च अयं धातुः आत्मनेपदी धातुः भवति। एवं खलु तत्र कथयिष्यते। नाम माघकाव्ये प्रार्थयन्ति इति न चौरादिकस्वार्थनिजन्तं तस्य आगर्वीयतया आत्मने प्रसङ्गात् इति। वा न वा? यतः पूर्वम् आगर्वीयाः पठिताः अस्माभिः। आगर्वीयाः केवले आत्मनेपदे एव भवन्ति। अन्यत्र तु यद्यपि णिचश्च इत्यनेन उभयपदित्वम् अस्माभिः दृष्टं, परन्तु आगर्वीयाः केवले आत्मनेपदे एव भवन्ति। एवं किल? प्रकृते च प्रार्थयन्ति शयनोत्थितं प्रियाः इत्यत्र च प्रार्थयन्ति इति कदापि न चौरादिकस्वार्थनिजन्तम् इदं भवितुं नार्हति इति। नाम शयनात् उत्थितः यः कश्चन प्रियः वर्तते तं प्रियं प्रार्थयन्ति। काः? प्रियाः प्रार्थयन्ति, नाम तस्य प्रार्थनां कुर्वन्ति। अत्र हेतुमण्यर्थः नास्ति इति अवधानं कुर्वन्तु। हेतुमण्यर्थः प्रकृते नास्ति। कुतः नास्ति? यतोहि ताः स्वयमेव प्रार्थनां कुर्वत्यः वर्तन्ते। काः? प्रियाः। प्रार्थनां न कारयन्त्यः सन्ति, परन्तु कुर्वत्यः वर्तन्ते। परन्तु स्वार्थ णिच् अत्र प्रौसरौपुरुगाद अर्थधातोः स्वार्थे णिच् अत्र यदि ग्राह्यः तर्हि आत्मनेपदं खलु प्रयोक्तव्यं। प्रार्थयन्ते शयनोत्थितं प्रियाः इत्येवम् आत्मनेपदं खलु प्रयोक्तव्यम्। एवं खलु? तदेव उक्तं, कथयन्नस्ति व्याख्या तस्य आगर्वीयतया आत्मनेपदप्रसङ्गात् इति खलु उच्यते। वा न वा? अग्रे कथयति नापि हेतुमण्यन्तं। तदेव कथयन्नस्ति। हेतुमण्यन्तम् अत्र नास्ति। कुतः? स्वामीष्टं याचते इति तदसम्भवात् इति। स्वामीष्टं, स्वामिना इष्टं याचते इत्यर्थे तद् असम्भवात्। एवं खलु? नाम स्वामिना यद् इष्टं वर्तते, किं तत्र यत्किमपि तद् याचते, नाम तस्य याचना कर्तव्या अस्ति। अतः कस्यचित् माध्यमेन तत्र प्रार्थनां कारयन्ति, एतादृशः प्रसङ्गः अत्र नास्ति। साक्षात् इमाः प्रियाः स्वयमेव प्रार्थनां कुर्वत्यः वर्तन्ते, न तु कारयत्यः वर्तन्ते इति भावः। कथयति न हि प्रयोजकव्यापाराभावे तत्प्रवृत्तिरस्तीत्यत आह। एवं खलु? इदानीं हेतुमण्यर्थः यदि कर्तव्यः तर्हि तत्र प्रयोजकव्यापारः कश्चन अपेक्षितः भवति खलु? वा न वा? प्रकृते प्रयोजकः एव नास्ति कोऽपि। प्रकृते तु साक्षात् शुद्धः कर्ता वर्तते। नाम प्रियाः अत्र प्रयोज्यकर्तृत्वं न भजन्ते, इमाः साक्षात् कर्तृत्वं भजन्ते। कैश्चित् प्रयोजिताः न वर्तन्ते इमाः। नाम अत्र प्रयोजककर्ता नास्ति। कथं न हि प्रयोजकव्यापाराभावे तत्प्रवृत्तिरस्ति इत्यत आह। तत्प्रवृत्तिः नाम प्रकृते हेतुमत्र णिचः इत्यर्थः। अत्र प्रतिपादयिष्यति
हेतुमण् निजेव अत्र वर्तते, तथापि हेतुमण्यर्थः अत्र नास्ति इति प्रतिपादयिष्यते इति अवधानं कर्तव्यम्। कथयति इत्यत आह किमाह निवृत्तेति मूले पश्यामः। निवृत्तप्रेषणात् धातोः हेतुमण्णौ शुद्धेन तुल्यः अर्थः, अयं सिद्धान्तः वर्तते। भाष्योक्तः एव सिद्धान्तः, परन्तु अस्य विचारः नाम अस्य अर्थः अवगन्तव्यः। कथयति निवृत्तं प्रेषणं यस्मात् सः निवृत्तप्रेषणः। कोऽर्थः इतोपि स्पष्टतया कथयति सम्प्रति अविवक्षितप्रेषणः इत्यर्थः। तादृशः यः धातुः तदेव कथयति। तस्मात् धातोः भूतपूर्वगत्या प्रेषणमादाय हेतुमण्णौ कृते शुद्धेन निज विहीनेन धातुना तुल्यः अर्थः प्रतीयते इत्यर्थः। एतद् इतोपि सरलतया कथयामि चेत् नाम यस्य धातोः प्रेषणार्थः निवृत्तः जातः भवति, सरलतया कथनीयं चेत् यत्र धातोः प्रेषणार्थः णिचि सत्यपि अविवक्षितः भवति, एषा विशिष्टा ईषच्च विचित्रा व्यवस्था वर्तते। एवं खलु नाम हेतुमण् णिच् अस्ति, तथापि तत्र प्रेषणार्थः न विवक्षितः भवति। निवृत्तप्रेषणार्थः धातुः तदा नाम णिचि सत्यपि तदा एव सम्पद्यते यदि तत्र णिचि सत्यपि प्रेरणार्थस्य विवक्षा न क्रियते। एवं खलु तर्हि तत्र किं णिज्विहीनेन धातुना तुल्यः अर्थः प्रतीयते। नाम तत्र णिच् अस्ति, तथापि तस्य ण्यन्तस्य अण्यन्तावस्थापन्नः भवति यः शुद्धः मूलधातुः, तस्य अण्यर्थ णिज् भिन्नः यः अर्थः भवति स एव अर्थः अत्र ण्यन्तस्यापि भवति इति उच्यते। अतः प्रकृते किं तेन प्रार्थयन्ति शयनोत्थितं प्रियाः। नाम हेतुमण् णिच् अस्ति चेदपि प्रकृते तदर्थस्य अविवक्षया शुद्धस्य धातोः अर्थ इत्येतस्य एव अत्र अर्थः तिष्ठति, अर्थ उपयाच्यायाम् इति तस्यैव अर्थः अत्र तिष्ठति। अतः हेतुमण् णिचि सत्यपि अत्र प्रेरणार्थः नास्ति। तस्मात् अत्र णिचश्च इत्यनेन परस्मैपदत्वं भवितुमर्हति। यत्तु आत्मनेपदीयं भवति, आत्मनेपदीयत्वं भवति तत्तु स्वार्थण्यन्तादुक्तं चुरादौ, तत्रापि आगर्वीयत्वात्, आगर्वीयाः आत्मनेपदिनः इति पूर्वमुक्तं, तत्तु स्वार्थणिचः विषये। अत्र स्वार्थणिच् नास्ति, अत्र हेतुमण् णिच् वर्तते, परन्तु हेतुमण् णिचि अपि हेतुमण्यर्थः नास्ति, शुद्धस्य धातोः एव अर्थः वर्तते इति तत्रैव भवति। अत्र यः धातुः निवृत्तप्रेषणः भवति, नाम प्रेषणार्थस्य यत्र निवृत्तिः जाता भवति तत्प्रसङ्गवशात् अवगन्तव्यं भवति। प्रसङ्गः नाम यथा प्रकृते अस्ति एव वा न वा। अत्र प्रियाः स्वयमेव प्रार्थयन्ते, स्वयमेव प्रार्थनां कुर्वत्यः वर्तन्ते, यतोहि अत्र प्रेरणार्थः नास्ति एव। अतः प्रसङ्गानुरोधेन विवक्षया च अत्र अयं धातुः अर्थधातुः निवृत्तप्रेषणः सम्पन्नः वर्तते सति णिचि अपि। अतः शुद्धेन धातुना तुल्यः एव अर्थः अत्र गृह्यते, प्रेरणार्थः धातुः प्रेरणार्थः अत्र न गृह्यते। परन्तु वैचित्र्यमिदं हेतुमण् णिच् अत्र तिष्ठति, हेतुमण् णिचः अर्थः अत्र न तिष्ठति। अतः हेतुमण् णिचं पुरस्कृत्य णिचश्च इत्यनेन पक्षे परस्मैपदत्वमपि भवति। प्रार्थयन्ते इत्यपि साधुरेव, परन्तु परस्मैपदत्वमपि भविष्यति णिचश्च इत्यनेन। यत्तु नित्यतया आत्मनेपदत्वम् आत्मनेपदप्रत्ययः एव भवति, तत्तु कीदृशात् स्वार्थण्यन्तात्, अयं न स्वार्थण्यन्तः। तत्र कथयति तदुक्तं निवृत्तप्रेषणात् धातोः प्राकृते अर्थे णिजिष्यते इति। इदञ्च णेरणौ यत्कर्मणौ चेत् सकर्तानाध्याने इति सूत्रे भाष्ये स्पष्टं। तत्र
अयं विचारः उक्तः वर्तते। अतः तत्र मूले उक्तं तेन प्रार्थयन्ति शयनोत्थितं प्रियाः इत्यादि सिद्धम् एवं सकर्मकेषु सर्वेषु ऊह्यम्। एष तु अन्येषु सकर्मकेषु अपि सर्वत्र इदं कथयन् अस्ति। एवं खलु इति अस्य कश्चन विशेषः अत्र उच्यमानः वर्तते। ग्रन्थान्ते कविप्रयोगस्य समर्थनं किञ्चन क्रियमाणम् अत्र वर्तते। बहवः भट्टोजिदीक्षितस्य एतं प्रयासम् अत्र नाङ्गीकुर्वन्ति। तत्र माघस्य प्रमादः वक्तव्यः इति कथनीयम्, अथवा कविप्रयोगत्वात् कथञ्चित् तस्य कथञ्चित् साधुत्वं ग्राह्यं, शिष्टत्वात् साधुत्वं ग्राह्यं, व्याकरणसिद्धं तु इदं नास्ति। णेरणौ यत्कर्मणौ चेत् सकर्तानाध्यान इति सूत्रे भाष्ये इदं यदि उक्तं तर्हि केषां प्रयोगाणां विषये इदम् उक्तं तत्तु तस्मिन् सूत्रे एव गत्वा अस्माभिः इतोपि उन्नतस्तरे अनुसन्धानं कर्तव्यम्, इतोपि अधिकस्य विषयस्य ज्ञानाय। समीचीनम् इति कश्चन विशेषः। अग्रे कथयति प्रकरणं समाप्तिं प्रति गच्छति खलु। अधुना कथयति इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदीव्याख्यायां बालमनोरमाख्यायां हेतुमण्णिचो निरूपणं समाप्तम्। मूले चापि इति तिङन्ते णिच् प्रकरणम्। एवञ्च मित्राणि सुहृदः, तत्र णिच् प्रकरणस्य अस्य 17 पाठः, अन्तिमश्च एषः पाठः अपि सम्पन्नतां गतः। तत्र अन्ते एतद् विचारद्वयम् ईर्ष्यते तृतीयस्येति वाच्यमिति, अपि च प्रार्थयन्ति शयनोत्थितं प्रियाः। अत्र निवृत्तप्रेषणाद्धातोः हेतुमण्णौ शुद्धेन तुल्योऽर्थः इति यदुच्यते सकर्मकाणां विषये, तत्र सर्वत्रापि सूक्ष्मतया पुनः पुनः च विचारस्य अपेक्षा अस्ति। अतः अहं चिन्तयामि भवन्तः किञ्चिद्वा अत्र ईषद् विचारसारल्यं प्राप्तवन्तः स्युः। इतोपि पूर्णतया अवगमनं तु भवन्तः पुनः पुनः विचिन्त्य एव कर्तुं शक्ष्यन्ति इति आशास्य अद्यतनपाठः अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति जणैर्पुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च णिच् प्रकरणस्य 17 अन्तिमश्च अयं पाठः सम्पन्नतां गतः। सम्पन्नतां च गतमिदं प्रकरणम् अग्रिमं प्रकरणमादाय अग्रिमे पाठे पुनः उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।